हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 41 श्लोका 4 मत् अङ्गसङ्गस्य मत् अङ्गसङ्गस्य मदङ्गसङ्गस्य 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 फलं न दूरे फलं न दूरे फलं न दूरे मदङ्गसङ्गस्य फलं न दूरे मदङ्गसङ्गस्य फलं न दूरे मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत् क्षणेन तावत् क्षणेन तावत् भवताम् अपि स्यात् भवताम् अपि स्यात् भवतामपि स्यात् भवतामपि स्यात् भवतामपि स्यात् क्षणेन तावत् भवतामपि स्यात् क्षणेन तावत् भवतामपि स्यात् क्षणेन तावत् भवतामपि स्यात् मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत् भवतामपि स्यात् मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत् भवतामपि स्यात् मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत् भवतामपि स्यात् इति उल्लपन् इति उल्लपन् इत्युल्लपन् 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 वल्लव तल्लचेभ्यः वल्लव तल्लजेभ्यः वल्लव तल्लजेभ्यः इत्युल्लपन् वल्लव तल्लजेभ्यः इत्युल्लपन् वल्लव तल्लजेभ्यः इत्युल्लपन् वल्लव तल्लजेभ्यः त्वं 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 पूतनाम् अतनुथाः पूतना अतनुथाः पूतनामातनुथाः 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 सुगन्धिं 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 त्वं पूतनामातनुथाः सुगन्धिं त्वं पूतनामातनुथाः सुगन्धिं त्वं पूतनामातनुथाः सुगन्धिम् इत्युल्लपन् वल्लव तल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम् इत्युल्लपन् वल्लव तल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम् इत्युल्लपन् वल्लव तल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम् मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत् भवतामपि स्यात् इत्युल्लपन् वल्लव तल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम् मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत् भवतामपि स्यात् इत्युल्लपन् वल्लव तल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम् मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत् भवतामपि स्यात् इत्युल्लपन् वल्लव तल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम् मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत्
भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम् मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत् भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम् मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत् भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम्